देवी नारायणीयं दशकं 3। जगत्सु सर्वेषु पुरा विलीनेषु एकार्णवेशेषधनौ प्रसुप्ते हरो सुरारे मधुकैटभाख्यो महाबलावप्सु विजकृतुर्द्वौ समासहस्रं यतचित्तवृत्ति वाग्बीजमन्त्रं वरदे जपन्तौ प्रसादिताया असुरो भवत्याः स्वच्छन्दमृत्युत्वमवापतुस्तौ एकाम्बुधौ तौ तरणोर्मिमाले निमज्जनोन्मज्जनकेळिलोलौ यदृच्छया वीक्षितमज्जयोनिं रणोत्सुकौ चतुरिद्धगर्वौ पद्मासनं वीरवरोपभोग्यं न भीरुभोग्यं न वराकभोग्यं मुञ्चेदमध्यैव न यासि चेत्त्वं प्रदर्शयस्वं युधि शौर्यवत्वम् इदं समाकर्ण्य भयाद्विरिञ्चः सुषुप्तिनिष्पन्दममोघशक्तिं प्रबोधनार्थं हरिमिद्धभक्त्या तुष्टावनैव जलदम्बुजाक्षः अस्पन्दता त्वस्य कयापि शक्त्या कृतेति मत्वा मतिमान् विरिञ्चः प्रबोधयैनं हरिमेव मुक्त्वा स्तोत्रैर्विचित्रैर्भवति मनौषीत् नुतिप्रसन्नाब्जभवस्य तूर्णं निःसृत्य विष्णो सकलाङ्गतस्त्वं दिवि स्थिता तत्क्षणमेव देवः निद्राविमुक्तो हरिरुत्थितोऽभूत् अतैष भीतं मधुकैटभाभ्यां विरिञ्चमालोक्य हरिर्जगाद अलं भयेनाहमिमौ सुरारी हन्तास्मि शीघ्रं समरेऽत्र पश्य एवं हरो वक्तरि तत्र दैत्यौ रणोत्सुको प्रापदुरिद्धगर्वौ तयोरविज्ञाय बलं मुरारिः युद्धोद्यतोऽभूदजरक्षणार्थं बिभे विरागादिमहारिपुभ्यः जेतुं यतिष्ये अहमिमान् सुशक्तान् तदर्धशक्तिं मम देहि नित्यं निद्रालसो मा च भवानि मातः काळि काळि महाकाळि भद्रकाळि नमोऽस्तु ते कुलं च कुलधर्मं च मां च पालय पालय सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते जय आदिपराशक्ति की जय।